श्रीमद् वाल्मीकि रामायणं युद्धकाण्डम् अष्टसप्ततितमः सर्गः। निकुम्भं निहतं दृष्ट्वा कुम्भं च विनिपातितं रावणः परमामर्षिं प्रज्वालानलो यथा। नैऋतक्रोधशोकाभ्यां द्वाभ्यां तु परिभू मूर्छितः करपुत्रं विशालाक्षं मकराक्षमचोदयं मचोदय गच्छ पुत्र मया क्षप्तो बलेनाभि समन्वितः राघवं लक्ष्मणं चैव जहितौ सवनौकसौ। रावणस्य वच श्रुत्वा शूरमानी करात्मजः बाडमित्यब्रवीत् दृष्टो मकराक्षो निशाचरं सोऽभिवाद्य दशग्रीवं कृत्वा चापि प्रदक्षिणं निर्जगाम गृहाच्छुभ्रान् रावणस्याज्ञया बली समीपस्थं बलाध्यक्षं करपुत्रो ब्रवीद्र वचः रथमानीयतां तूर्णं सैन्यं त्वानीयतां त्वरात् तस्य तद्वचनं श्रुत्वा बलाध्यक्षो निशाचरः स्यन्दनं च बलं चैव समीपं प्रत्यपादयत् प्रदक्षिणं रथं कृत्वा समाहूय निशाचरः सूतं संचोदयामास शीघ्रं वैरथमा आवह। अत तान् राक्षसान् सर्वान् मकराक्षो ब्रवीद्दिदं यूयं सर्वे प्रयुध्यत्वं पुरस्तान् मम राक्षसाः अहं राक्षसराजेन रावणेन महात्मना आज्ञप्तः समरे हन्तुं तावुभौ रामलक्ष्मणौ अद्य रामं वदिष्यामि लक्ष्मणं च निशाचराः शाकामृगं च सुग्रीवं वानरांशरोत्तमैः अद्य शूलनिपातैश्च वानराणां महाचमूं प्रदहिष्यामि सम्प्राप्तां शष्केन्दनमिवानलः। मकराक्षस्य तच्छ्रुत्वा पचनं ते निशाचराः सर्वे नानायुधोपेता बलवन्तः समाहिताः ते कामरूपिण क्रूरा दंष्ट्रिरा पिङ्गलेक्षणाः पिङ्गलेक्षणः मातङ्गा इव नर्दन्तो भयावः परिवार्य महाकाया महाकायं करात्मजम् अभिजग्नुस्ततो दृष्टाश्चालयन्तो नभस्थलं शङ्खभेरिसहस्राणाम् आहतानां समन्ततः क्षेलितास्फोटितानां च तत्र शब्दो महानभूत् प्रभष्टोत करात्रस्य प्रतोदसारतेस्तदा पपात सहसा दैवा ध्वजस्तस्य तु राक्षसः तस्य ते रथसंयुक्ता हया विक्रमवर्जिताः चरणैराकुलैर्गत्वा दीनासहस्रमुखाय ययुः पवाति पवनस्तस्मिन् सम्पासुखरदारुणः निर्याणे तस्य रौद्रस्य मकराक्षस्य दुर्मतेः तानि दृष्ट्वा निमित्तानि राक्षसा वीर्यवत्तमाः अचिन्त्य निर्गता सर्वे यत्र तौ रामलक्ष्मणौ गणगजमहिषङ्गतुल्यवर्णोः समरसुखेश्वसकृद्र दासि भिन्नाः अहमहमिति युद्धकौशलास्ते रजनिचरा मुर्मुहुस्ते अहमहमिति युद्धकौशलास्ते रजनिचराः परिबभ्र मुर्मुहुस्ते। इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे अष्टसप्ततितमः सर्गः।